अभिवादये। अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य भुवनेश्वरे उत्कर्ष ओडिशा मेक इन ओडिशा इत्याख्यस्य विशेषसम्मेलनस्य उद्घाटनं कुर्यात्। तत्र अनेक विषयाश्रितसहमतिषु हस्ताक्षरम् अपि जायेत। अद्य दिल्ली विधानसभा निर्वाचनम् अभिलक्ष्य अनेक दलानां शीर्षस्तरीयाः नेतारः स्युः संलग्नाः प्रचारकार्ये। अमित शाहः, योगी आदित्यनाथः, राहुल गान्धिः, अरविन्द केजरीवालः च सम्बोधयेयुः अनेकत्र जनसभाः अद्य। महाकुंभे अनुभूयते अभूतपूर्वा आस्थालहरी। गतदिनद्वये सपादत्रिकोटितः अपि अधिकाः श्रद्धालवः तत्र वहितवन्तः पुण्यावगाहनम्। द्वितीयम् अमृतस्नानं तावत् श्वः मौन्यमावस्यायाः पवित्रे काले। प्रधानमन्त्री नरेन्द्र मोदी संयुक्त राज्य अमेरिकीयेन राष्ट्रपतिना सह साधितवान् दूरभाषपरं संवादम्। द्वितीय कार्यकालस्य अभिनन्दनं स्वीकृतवान् ट्रम्प इत्येषः। व्हाइट हाउस पक्षतः वक्तव्यम्। प्रधानमन्त्रिणः मोदिनः संयुक्त राज्य अमेरिकीय यात्रा योजना विषये जाता चर्चा। अथ उत्तराखण्डे अद्य प्रभृति 38तमस्य राष्ट्रिय क्रीडा योजनस्य जायेत समारम्भः। प्रधानमन्त्री मोदी कुर्यात् उद्घाटनम् एतस्य समायोजन विशेषस्य। 32 स्पर्धासु प्रायः 10,000 क्रीडकाः अत्र कुर्युः प्रतिभागम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य भुवनेश्वरे उत्कर्ष ओडिशा कॉन्क्लेव इत्येतस्य सम्मेलनस्य उद्घाटनं कुर्यात्। द्विदिवसीये सम्मेलने एतस्मिन् 20 देशानां प्रतिनिधीन् समेत्य 7,000 प्रतिनिधयः सम्मिलिताः भवेयुः। बृहत्तम व्यावसायिक सम्मेलनाय ओडिशा राज्यं पूर्णतः सज्जमस्ति। एतेन सम्मेलनेन सुदृढार्थव्यवस्थायै अथ कृषकश्रमिकेभ्यः नवाः सम्भावनाः दिग्गोचरीभूताः भवेयुः। सम्मेलने शताधिकेषु ज्ञापनपत्रेषु हस्ताक्षराणि अपि तत्र भवेयुः। अद्य दिल्ली विधानसभा निर्वाचनम् अभिलक्ष्य अनेक दलानां शीर्षस्तरीयाः नेतारः प्रचारकार्ये संलग्नाः भवेयुः। अमित शाहः, योगी आदित्यनाथः, राहुल गान्धिः, अरविन्द केजरीवालः च दिल्ल्याः अनेकत्र तत्र जनसभाः सम्बोधयेयुः। निर्वाचनप्रचाराय दलेभ्यः सप्ताहस्य एतस्य एव समयः अवशिष्टः अस्ति इति अवधातव्यम्। गणतन्त्रदिवसावसरे अमृतसरे जनपदस्य टेरिटेज स्ट्रीट इत्याख्ये स्थले बाबा साहेब भीमरावाम्बेडकरस्य प्रतिमाखण्डनप्रकरणं विरुध्य अमृतसरपिधानाह्वानं ह्यः आसीत्। अवधेयास्पदमस्ति यत् उपद्रविभिः प्रतिमासमक्षं सन्निहिता संविधानप्रतिमा अपि अग्निना खण्डिता। अमृतसरे बाबा साहेब आम्बेडकरस्य प्रतिमाखण्डनम् अथ संविधानप्रतिमायाः अग्निना विनाशप्रकरणानन्तरं दलितसमाजे रोषः व्याप्तः। सममेव एतत् प्रकरणम् आलक्ष्य राजनीतिः अपि उष्णीभूता। भारतीय जनता पार्टी इति दलेन गतदिने वार्ताहरमन्त्रणां माध्यमेन आम आदमी पार्टी इति दलं भृशं भर्त्सितम्। सांसदः दलप्रवक्ता संबितः पात्राः उक्तवान् यत् अमृतसरे बाबा साहेब प्रतिमाखण्डनं पञ्जाब शासनस्य विफलतायाः प्रमाणमस्ति इति। केन्द्रप्रशासनेन स्वीयकर्मचारिभ्यः NPS इत्येतस्याः अर्थात् राष्ट्रियसेवानिवृत्तिप्रणाल्याः अन्तर्गतम् एकीकृतसेवानिवृत्तियोजनायाः विकल्पः प्रस्तुतः अस्ति। एतस्मिन् विषये अधिसूचना अपि प्रख्यापितं गता अस्ति। ध्यातव्यमस्ति यत् एकीकृतसेवानिवृत्तियोजना प्रशासनस्य नूतना योजना अस्ति या गतवर्षस्य ऑगस्ट मासे एव घोषिता आसीत्। एषा हि योजना तेभ्यः कर्मिभ्यः अस्ति ये पूर्वतः एव NPS इत्येतस्याम् अर्थात् राष्ट्रियसेवानिवृत्तिप्रणाल्याम् अन्तर्हिताः सन्ति। वस्तुतः पुरातनसेवानिवृत्तियोजनायाः अथ राष्ट्रियसेवानिवृत्तिप्रणाल्याः संयोजनेन एकीकृतसेवानिवृत्तियोजना एषा
विनिर्मिता अस्ति। कर्मिणः मृत्योः पश्चात् तस्य परिवारस्य कृते सेवानिवृत्तिराशेः प्रतिशतं षष्टिमितः भागः प्रदीयेत। एषा एकीकृतसेवानिवृत्तियोजना तावत् एतस्य वर्षस्य जनवरी मासस्य 24 दिनाङ्के अधिसूचनानुसारं प्रवर्तमानस्वरूपे आगता स्यात्। देशे च योजना एषा साकल्येन ऐषमः एप्रिल् मासस्य प्रथमदिनाङ्कतः व्यवहारपथे प्रवर्तिता दृश्येत। जनवरी मासस्य 29 दिनाङ्के अर्थात् श्वः भारतीय अन्तरिक्षानुसन्धानसङ्घटनं पुनरपि कीर्तिमानं विशिष्टम् अर्जितुं सिद्धम्। श्रीहरिकोटास्थलात् इत्यत्र तावत् GSLV F-15 इत्येतस्य प्रक्षेपणं तदा भवेत्। एतस्याः सज्जताशृङ्खलायाः क्रमे GSLV F-15 इत्येतद् अन्यत् प्रक्षेपणस्थानं प्रति नीतं गतम्। एतद्धि प्रक्षेपणं GSLV इत्यस्य 8मः परिचालनपरः पदक्षेपः स्यात्। अथ भारतस्य प्रक्षेपणस्थानकात् श्रीहरिकोटा इत्यस्मात् 100तमं प्रक्षेपणं च एतद् भवेत् इत्यपि अवधातव्यं तथ्यम्। अथ महाकुम्भसम्बद्धा वार्ता। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः ह्यः प्रयागराजस्य संगमतटे पुण्यावगाहनं विहितवान्। एतस्मिन् अवसरे तेन महाकुम्भमेलकगतानां व्यवस्थानामपि समीक्षणं विहितं। तेन सह उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अपि उपस्थितः आसीत्। एतस्मिन् क्रमे जूना अखाड़ा इत्यस्य आचार्यमहामण्डलेश्वरेण अथ अन्यैः सद्भिः सह मेलनं प्रसादग्रहणमपि गृहमन्त्री विहितवान्। ततः गुरुशरणानन्दवर्यस्य आश्रमं सम्प्राप्य असौ गुरुशरणानन्दवर्यं गोविन्दगिरिमहाराजम् अपि सम्मिलितवान्। स्वकीयप्रवासावधौ शृङ्गेरी पुरी द्वारका सम्बद्धैः शङ्कराचार्यैः सह अपि तेन विशेषमेलनं विहितम्। प्रयागराजीये संगमतटे स्वामी रामदेवेन अमित शाहः सनातनधर्मस्य गौरवभूतत्वेन प्रतिपादितः। तेन उक्तं यत् कालखण्डः अपि एषः सनातनसंसारार्थं गौरवकरः अस्ति इति। शाह जी हमारे सनातन धर्म के गौरव हैं और ये महाकुंभ पर्व ये हमारे सनातन धर्म का सबसे बड़ा अनुष्ठान है, जहाँ पर सारी दैवी शक्तियों के आशीषों से अभिषिक्त होके अपने व्यवहारिक और पारमार्थिक जीवन को हम पुण्यों से अपलावित करते हैं। तो ये सनातन युग का गौरव काल है और ऐसे इस गौरव काल में जब सारे ब्रह्मांड से एक दिव्य अमृत वृष्टि हो रही है इस प्रयागराज में, इसमें देश के गृह मंत्री आकर के जब यहाँ के जल से अभिषिक्त होते हैं तो यह हमारे सनातन धर्म के लिए बहुत ही गौरव की बात है। महाकुंभे प्रतिदिनम् आराष्ट्रात् साधु सज्जनगणाः आगच्छन्तः सन्ति। महाकुंभस्य पावनावसरे बागेश्वरधाम प्रमुखः धीरेन्द्रकृष्णशास्त्री अपि प्रयागराजं प्राप्तवान्। संगमस्य पवित्रजले स्नानं विधाय शास्त्रीवर्यः परमार्थनिकेतनप्रमुखेण स्वामी चिदानन्द सरस्वती इत्यमुना साकं मेलनाय अरेलघाटस्थितं तदाश्रमं गतवान्। एतदवसरे धीरेन्द्रशास्त्री प्रोक्तवान् यत् महाकुम्भः भक्तानां स्वामिसेवकानां भगवद्भक्तानामपि वस्तुतः संगमः अस्ति। असौ प्रोक्तवान् यत् स्वामी चिदानन्द महाराजः महाकुम्भे सज्जनानां महासंगमे अग्रेसरः अस्ति इति। दास और स्वामी का संगम है, भक्त और भगवान का संगम है। और अनूठा प्रयोग ये हो रहा है कि यहाँ पर परम पूज्य श्री परमार्थ निकेतन वाले परम पूज्य श्री चिदानंद मुनि जी महाराज जी सभी संतों का महासंगम करवा रहे हैं, क्योंकि ये महाकुंभ है। तो अब महाकुंभ में महासंगम होना चाहिए। 30 तारीख को यहाँ पर हिंदू राष्ट्र के लिए, हिंदुत्व को जगाने के लिए और भारत को बचाने के लिए पूरे संत यहाँ पर आकर के एक धर्म संसद का आयोजन करेंगे। प्रयागराज महाकुंभे आस्थायाः अद्भुतं दृश्यं तावत् दरी दृश्यमानमस्ति। श्रद्धाविश्वासपूरिताः जनाः संगमतीर्थे आस्थापरकस्नानाय प्रतिदिनं कोटिसंख्याकायां तत्र दरीदृश्यन्ते। श्वः मौनी अमावस्यावसरे स्नानस्य विशेषमहत्त्वं शास्त्रेषु तत्र यत् ख्यापितमस्ति तस्मिन् विषये बुद्धेश्वरमहादेवस्य
पीठाधीश्वरेण राजकुमारेण ख्यापितं यत् कथं संगमतीर्थस्य पवित्रजलस्नानेन मनुष्यः फलीभूतः भवति इति। जनमानस स्नान कर रहे हैं तो मानस में लिखा हुआ है काग होई कौवा जो है स्नान करता है तो कोयल हो जाता है। ये वाह शरीर से शुद्धता नहीं है, ये आंतरिक शरीर का शुद्धता है, जिससे हमारा जब स्नान करते हैं तो सुषुम्ना नाड़ी चलती है, जो कई हजार वर्ष तपस्या करने के बाद व्यक्ति को प्राप्त होता है। वो एक बार संगम में स्नान करने से ही प्राप्त हो जाता है। प्रधानमंत्री नरेंद्र मोदी संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यमुना साकं दूरभाषमाध्यमेन मन्त्रणां वहितवान्। प्रधानमंत्री मोदी ट्रम्प इत्येतस्मै द्वितीय कार्यकालम् आलक्ष्य वर्धापनानि अपि प्रदत्तवान्। उभौ नेतारौ परस्पर सहयोग संवर्धनाय चर्चाम् अनुष्ठितवन्तौ। उभौ नेतारौ हिन्द प्रशान्त पश्चिम एशिया यूरोप क्षेत्रेषु सुरक्षां समेत्य अनेकेषु प्रकरणेषु अपि विशेषतः तत्र दूरभाषमाध्यमेन एव चर्चितवन्तौ। भारत इंग्लैंड दलयोः मध्ये जायमानायाः 20-20 प्रारूपपरायाः पञ्चस्पर्धासमन्वितायाः शृङ्खलायाः तृतीया स्पर्धा अद्य सायं राजकोटनगरे क्रीड्येत। इतः पूर्वं जाते स्पर्धाद्वये तावत् भारतीयदलेन सप्रभुत्वं विजयः समर्जितः अस्ति। एतस्मिन् क्रमे अपि स्पर्धां विजित्य तावत् 20-20 प्रारूपपरां पञ्चस्पर्धासमन्वितां शृङ्खलामेव साक्षात् जेतुं भारतीयं दलं सर्वथा तत्परं स्यात्। तावत् हॉकी क्रीडा गता वार्ता। तत्र महिला हॉकी इंडिया लीग इत्येतस्याः प्रतियोगितायाः वैजयन्ती ओडिशा वारियर्स इत्येतेन दलेन समर्जिता। महिलावर्गीये निर्णायके हि द्वन्द्वे ओडिशा वारियर्स इत्येतेन दलेन सूरमा हॉकी क्लब इत्येतत् दलम् एकगोलाङ्कापेक्षया द्विगोलाङ्कसमर्जनपुरस्सरं पराजितम्। ध्यातव्यमस्ति यत् महिला हॉकी इंडिया लीग इत्येतस्याः प्रतियोगितायाः एतत् प्रथमं संस्करणम् आसीत्। उत्तराखण्डे अद्य प्रभृते 38तमस्य राष्ट्रीय क्रीडा समायोजनस्य समारम्भः जायेत। प्रधानमन्त्री मोदी एतस्य समायोजनविशेषस्य उद्घाटनं कुर्यात्। 32 स्पर्धासु अत्र तावत् प्रायः 10,000 क्रीडकाः प्रतिभागं कुर्युः। प्रतियोगितायां 35 क्रीडास्पर्धासु तत्र राज्यस्थापनानन्तरम् एतत् प्रथमवारं यत् उत्तराखण्डेन एतासां क्रीडानाम् आयोजनं विधीयते। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।